ॐ श्रीमात्रे नमः गते कर्णाभ्यर्णं गते कर्णाभ्यर्णं गरुतैव पक्ष्माणि दधति गरुतैव पक्ष्माणि भेतुश्चित्ता पुरां भेतुश्चित्ता प्रसमरसविद्राव फले त्रसमरसविद्रा वणफले इमे नेत्रे गोत्रा इमे नेत्रे गोत्रा धरपतिकुलोत्तम सकलिके धरपतिकुलोत्म सकलिके तवा कर्णाकृष्टवा कृष्टा, तवा करना कृष्टा। विलासं कलयतः स्मरसरविलासं कलयतः गते कर्णाभ्यर्णम् गरुतैव पक्ष्माणि दधति पुरा भेतुश्चित्तप्रसमरसविद्रावणफले इमे नेत्रे तिकुलोत् सकलिके तवाकर्णाकृष्ट स्मरसरविलासं कलयतः ॐ श्रीमात्रे नमः